मंगलाचरण चिंता संतान हंतारो यत्पादाम्बुजनेन यं शान्तिचार्यान् प्रणमामि मुहुर्मुहुः यदनुमोदन्तु सर्वदुःखादिको भवेत् तमहं सर्वदा वन्दे श्रीभगवद्भक्तनन्दनम् अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः नमामि हृदये शीर्षे लीलाक्षीराब्धिशायिनम् लक्ष्मी सहस्रदीर्घी सेव्यमानं कलानिधिम् चतुर्भीष्टः सर्वे विराजते योऽसौ पञ्चतारकैः श्रीतबन्धी श्रीवल्लभपदसो और नमः आवे हो और नमः आवे हो बड़ी पुराना खटदर्शनानि के जो कछु को बतावे हो और न मन में आवे हो और न मन आवे जब सबके अन्य सुभावे हो सबके जितति हो और न मना में आवे हो और न मना में आवे जब नंद शरण सोई जान पावे हो नंद और न मना में आवे हो
दृढ़ का निश्चय परिशोधि गावे हो जिनको करो गावे हो रसिक और नमन में आवे हो और नमन પદ્મનાભદાસનો પેલો પ્રશ્ન. તો પ્રથમ પદ્મનાભદાસ व्यासासन बैठते सो कनौज में आप अपने घर कथा कहते ऊंचे आसन बैठते काहू के घर जानो न पर व्रती घर बैठे चली आवत या भाती रहते। तो इस समय से आचार्य जी आप कनौज पधारे। तब पद्मनाभ दास दर्शन को आए। तब पद्मनाभ दास ने श्री आचार्य जी महाप्रभु के से मुख से भगवत वार्ता को प्रसंग सुने। तब जानी जो ये साक्षात ईश्वर है, श्री पूर्ण पुरुषोत्तम यही। सो पुरुषोत्तम जानी के पद्मनाभ दास आचार्य जी की सरणी आई का नाम पायो पाछे समर्पण करवायो। पाछे उत्थापन के समय से आचार्य जी ने पोथी खोली। तहाँ रामदेव दास संभलवारे के घर विराजे हते। सो पद्मनाभ अपने घर से आए श्री आचार्य जी को दंडवत करी के बैठे। तब श्री आचार्य जी ने निबंध को श्लोक कयो। तो श्लोक पठनीयं प्रयत्नेन सर्वहेतु विवर्जितं वृत्त्यर्थं नैव युञ्जीत प्राणैः कण्ठगतैरपि तद्भावे यथैव स्यात् तथा निर्वाहमाचरेत। त्रयाम्येन केनापि भजन् कृष्णं वा पुण्यात्। यह श्लोक पढ़े। सो पद्मनाभ दास जी के अंजुलि भरी के संकल्प कियो। जो कथा कही के
वृत्ति न करूंगा। ऐसे श्याटे जी ने आगे संकल्प कियो। तब श्याटे जी कहे, जो श्री भगवत व्रतार्थ न कहनो, और तो तुम्हारी वृत्ति है, तुम ब्राह्मण हो। ताते और महाभारत इत्यादि को तो कहा, इत्यादि तो कहनो। तब पद्मनाभ दास ने कहो, जो महाराज अब तो संकल्प कियो सो तो कियो, ताते कछु न कहनो। तब आचार्य जी ने कही, जो तुम तो गृहस्थ हो, कौन भांति सो निर्वाह करोगे। अब पद्मनाभ ने श्री आचार्य जी से कहू, जो श्री भागवत व्यर्थार्थ न कहूँगो, और जीजमान के घर वृत्ति कर लाऊंगो, ताते निर्वाह करूंगो। पाछे जीजमान के घर वृत्यार्थ गए। तीन ने बहुत आदर कियो। तब पद्मनाभ दास के मन में ग्लानि आई, जो पहले तो कबहू भिक्षा करी नाही, अब वैष्णव भय पाछे भिक्षा मांगन निकस्यो, सो उचित नाही। पहले तो उपवित घरे में हतो, माला पहली ताको तो यह भिक्षा वृत्ति उचित नहीं। तब पैरी संकल्प कियो, जो भिक्षा वृत्ति न करूंगा। तब पैरी श्री आचार्य जी ने पूछी, जो अब निर्वाह कैसे करोगे। तब पद्मनाभ दास ने कही, जो वैश्य वृत्ति करी निर्वाह करूंगा। पाछे कोरी बेचते लकड़ी ले आवते परी, और बात न विचारी देहादि प्रयोत सेवा कीनी। ऐसे આપણે આમાંથી શીખ મળે છે કે આપણે આપણા ધર્મની વાત કે ભગવદ ગીતા કે એવા બધા જે ઇતિહાસ કે એ બધાથી કોઈના સામે કે વૈષ્ણવ ના હોય એમના સામે ના કહેવાના. એટલે ભાગવતજી ખાલી વૈષ્ણવ થઈને અને અન્ય સાથે તો વાત ઓછી કરવી જોઈએ, વ્યવહારમાં ભેદ કેટલું. બાકી ભાગવત આદિની વૃત્તિ ન કરવી જોઈએ. એટલે ભાગવત આદિ ભણાવી અથવા એની કથા વાંચન કરી અને એના પૈસા ન લેવા જોઈએ. કેમ કે ભાગવત એ આપણે ઠાકુરજીની જેમ જ આપણે ભાગવતજીને પણ માનીએ છીએ. ઠાકુરજીના નામ પર આપણે ક્યારેય પણ પૈસા લઈએ કોઈ પાસે? ન લઈએ. એને શું કહેવાય? દેવદ્રવ્ય. ઠાકુરજીનું ભેટ આવેલું હોય એને શું કહેવાય? દેવદ્રવ્ય. પછી આપણે વપરાય? ન વપરાય. અને બીજું, ઠાકુરજીના નામે પૈસા લેવાય જ નહીં. એ શું છે? બહુ મોટો પાપ કહેવાય. તો ઠાકુરજીનું નામ પણ વેચાય નહીં, વેચી ન શકાય. તો ભાગવતજી શું છે? ઠાકુરજીનું નામ જ છે ને. એટલે ભાગવતજીમાં શું છે? ઠાકુરજીના નામ છે, ઠાકુરજીની લીલા છે. તો એને કોઈને કહી અને પૈસા કેવી રીતે લઈ શકાય? ન લઈએ. એટલે એ ભાગવત કોઈ ધંધાનું
સાધન નથી એવું થયું ને. બીજું થઈ ગયું. શબ્દ છે કોઈ? આચાર્યજી એટલે જે શાસ્ત્રને વાંચે, પોતાના જીવનમાં લીએ અને પોતાના શિષ્યોને સમજાવે તેને આચાર્યજી કહેવાય. સમર્પણ કેવું કઈ છે? એનો મતલબ કે આપણો જે બી છે ઠાકોરજી સમર્પણ, એટલે આપણું બધું ઠાકોરજી નું છે. આપણું થઈ ગયું. હવે આગળ કૃષ્ણાષ્ટક કરો છો. म्लेच्छाक्रान्ते सुदेशेषु पापैकनिलयेषु च व्यग्रलोकेषु कृष्ण गतिर्मतीर्थवर्येषु दैवेषु कृष्णैव गतिर्मम. अर्पण उकरीश गंगादितीर्थवर्येषु दुष्टैरेवावृतेष्विह तिरोहितार्तिदेवेषु कृष्ण एव गतिर्मम. છઠ્ઠાથી કરવાનું છે, ક્યાંથી કરવાનું છે? ચોથાથી કરવાનું છે. અહંકાર વિમૂઢેષુ સત્સુ પાપાનુવર્તિષુ લાભ પૂજાર્થ યજ્ઞેષુ કૃષ્ણ એવ ગતિર્મમ. વેણુ જી લાલન. अपरिज्ञाननष्टेषु मन्त्रेषु व्यतयोगिषु तिरोहितार्थदैवेषु कृष्ण एव गतिर्मम. तिरोहितार्थ देवेषु देवेषु છે ને, દેવ દૈવ નથી, દેવ દેવેષુ. જી લાલન. नानावादनष्टेषु सर्वकर्मविधादिषु पाषण्डिकप्रयत्नेषु कृष्ण एव गतिर्मम. अजामिलादिदोषाणां नाशकोऽनुभवेत्सितः व्यापिताखिलमाहात्म्यः कृष्ण एव गतिर्मम. प्राप्ता सकला देवा गणिता नन्दकं जगत् पूर्णानन्दो हरिस्तस्मात् कृष्ण एव गतिर्मम. विवेकधैर्य भक्त्यादि रहितस्य विशेषतः पापासक्तस्य दीनस्य कृष्ण एव गतिर्मम. जी लालन. सर्वसामर्थ्य सहित सर्वत्रैवाखिलार्थकृत शरणस्थ समुद्धारं कृष्णं विज्ञापयाम्यहम्. कृष्णाश्रयं निगन्तोत्रं यः पठेत् कृष्णसन्निधौ तस्याश्रयो भवेत् कृष्ण इति श्रीवल्लभो ब्रवीत्. इति श्रीवल्लभाचार्यस्य स्तोत्रं सम्पूर्णम्. भक्तिवर्धिनी यथा भक्तिः प्रबुद्धा स्यात्
तथोपायो निरूप्यते। बीजभावे दुर्गे तु स्यात् त्यागात् श्रवण कीर्तनात्। बीजदार्ढ्य प्रकारस्तु गृहे स्थित्वा स्वधर्मतः अव्यावृतो भजे कृष्णं पूजया श्रवणादिभिः અહીંયાથી કરવાનું છે એક કયો છે અર્પણ व्यावृतोऽपि हरो चित्तं श्रवणादो न्यसेत् सदा ततः प्रेम तथा शक्तिः व्यसनं च यदा भवेत्। બરાબર છે ને નહીં બરાબર છે હવે અહીંયાથી કરવાનું છે ને આપણે તતઃ કે થઈ ગયું છે બીજમ તદ ઉચ્યતે બીજમ તદુચ્યતે શાસ્ત્રે દૃઢમ આ થઈ ગયું છે ને આ એક થઈ ગયું છે હજી પણ વેણુ બોલીશ बीजं तद उच्यते शास्त्रे दृढं यन्नापि नश्यति स्नेहाद् विनाशः। जो मारी पाछड़ बोल स्नेहाद् राग विनाशस्यात् आसक्त्या स्याद् गृहारुचिः પછી ગૃહસ્થાનામ बाधकत्वं गृहस्थानां बाधकत्वं જો આંગળી રાખી રાખીને બોલશો ને તો સરસ થશે ગૃહસ્થાનામ બાધકત્વમ અનાત્મત્વમ અનાત્મત્વંચ
भासते भासते गृहस्थानां बाधकत्वं गृहस्थानां बाधकत्वम् अनात्मत्वं च भासते अनात्मत्वं च भासते यदा स्यात् यदा स्यात् व्यसनं व्यसनं कृष्णे कृष्णे यदा स्यात् व्यसनं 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 कृष्णे कृतार्थः कृतार्थः स्यात् स्यात् कृतार्थः स्यात् कृतार्थस्यात् तदैव हि तदैव हि कृतार्थः स्यात् तदैव हि कृतार्थः स्यात् तदैव हि यदा स्यात् व्यसनं कृष्णे यदा स्यात् व्यसनं कृष्णे कृतार्थः स्यात् तदैव हि कृतार्थस्यात् तदैव हि गृहस्थानां बाधकत्वम् अनात्मत्वं च भासते यदा स्याद्वसनं कृष्णे कृतार्थः स्यात् तदैव हि गृहस्थानां बाधकत्वम् अनात्मत्वं च भासते यदा स्याद् व्यसनं कृष्णे कृतार्थः स्यात् तदैव हि गृहस्थानां बाधकत्वम् अनात्मत्वं च भासते यदा स्याद् व्यसनं कृष्णे कृतार्थः स्यात् तदैव हि गृहस्थानां बाधकत्वम् अनात्मत्वं च भासते यदा स्यात् व्यसनं कृष्णे कृतार्थः स्यात् तदैव हि वेणु जिलालन गृहस्थानां बाधकत्वम् अनात्मत्वं च भासते यदा स्याद् व्यसनं कृष्णे कृतार्थः स्यात् तदैव हि સુંદર ઠીક છે આજે સમય થયો છે અને આગળ હવે છે ને પ્રમેય રત્ન સંગ્રહ તો ફરીથી જોડાજો આ હું લાઈન કટ કરું છું હવે ફરીથી જોડાજો